नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्विदं ब्रह्मासि त्वं ज्ञानप्रकाशि नित्यं ऋतं वाच्मि सत्यं वाच्मि अवत्वमाम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वातात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयत्वं चिन्मय त्वमानन्दमयत्वं ब्रह्ममय त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं दोस्तात्रयातीतः त्वं देहत्रयातीतः त्वं कुलत्रयातीतः त्वं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुत्वं तत्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भुवस्वरं गणादें पूर्वमुच्चार्य वर्णादें अनुस्वारपरतरः अर्धेन्दुलसितं तारेण रुद्धं एतत्तव मनुस्वरूपं गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारशान्तरूपं बिन्दुरुत्तररूपं नादः सन्धानं ससंहिता सन्धिः सैषा गणेशविद्या गणकऋषिः नित्यद्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रजन्तवरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च शिष्टादौ प्रकृते पुरुषात् परम् ॐ तच्चैयारावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिकातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः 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 सहस्रशीर्षपुरुष सहस्राक्ष सहस्रपात् सभूमिं विश्वतो वृत्वा अत्यदिष्टदशाङ्गुलं पुरुष एवेदगं सर्वं यद्भूतं यच्च भव्यं
उतामृतत्सस्येशानः यदन्नेनातिरोहते एतावानस्य महिमा अतो जायागच्छ पौरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवे त्रिपादोर्ध्वोदयत्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं व्यक्रामत शोषणानशने अभि तस्माद्विराडजायत विराज अतिपूरुषः स जातो अत्यरिच्यत पश्चाद्भूमिमतो पुरा यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यं ग्रीष्मयिद्मशरद्दवे सप्तास्यासन्तर्दया त्रिसप्तसमिधकृताः देवा यद्यज्ञं तन्वानाः अबध्नन् पुरुषं पशुं तं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यार्चयच्चय तस्माद्यज्ञ सर्वहुतः संहृतं पृषदाज्यं पशोगत्तागच्चक्रे वा व्यान आरण्यान् ग्राम्याच्चय तस्माद्यज्ञ सर्वहुतः शुचसामानि जग्निरे चन्दागुंसि जग्निरे तस्मात् यजुत्तस्मादजायत तस्मादश्वा अजायन्त एके च भयादतः गावो जग्निरे तस्मात् तस्माज्जाता अजावया यत्पुरुषं तदुः कथिता व्यकल्पयन् मुखं किमस्य कौ बाहो कावोरोपादावुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृता ओरो तदस्य यद्वैश्य पद्भ्यागं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुसूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शिष्णोर्द्यौ समवर्तत पद्भ्यां भूमिर्दिश श्रोत्रात् तथा लोकागम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसत्तु पारे सर्वाणि रूपाणि विचित्य धीर नामानि कृत्वा अभिवदन्ते दाता पुरस्ताद्यमुजार शक्रप्रविद्वान् प्रतिशत्र तत्र तमेवं विद्वानमृतय्य भवते नान्यपन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सचन्ते यत्र पूर्वे साध्य सन्ति देवाः अद्भ्यस्सम्भूतपृथिव्यैरसाच्च विश्वकर्मणः समवर्ततादि तस्य त्वष्टा विदधद्रूपमेते तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृतय्य भवति नान्यपन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्ता अजायमानो बहुधा विजायते तस्य परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदस यो देवेभ्य आतपते यो देवानां पुरोहितः पूर्वो यो देवेभ्य जातः नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्त
देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वशे रेच्यते लक्ष्मीश्च पत्नो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टं मनीषाण अमुं मनीषाण सर्वं मनीषाण तच्चयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्ति शान्ति शान्ति। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवमक्षरं परमं पदं विश्वतः परमा नित्यं विश्वं नारायणं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवते पतिं विश्वस्यात्मेश्वरगं शाश्वतगं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणपरः नारायणपरं ब्रह्मतत्त्वं नारायणपरः नारायणपरो ध्याता ध्यानं नारायणपरः यच्च किञ्चिज्जगत् सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगुं समुद्रेऽन्तं विश्वशम्भुवं पद्मकोशप्रतीकाशगं हृदयं चाप्यधोमुखम् अतो नित्यावितस्यान्ते नाभ्यामुपरि तिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं मात सन्ततगं शिलाभित्तुलम्बत्य कोशसन्निभं तस्यान्ते सुशिरगं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतो सोऽग्रभुग्विभजन्तिष्ठन्नाहारमजरः कविः तिर्यगोर्ध्वमदश्यायि रश्मयस्तस्य सन्तता सन्तापयसि त्वं देहमापतलमस्तकः तस्य मध्ये वह्निशिखा अनिर्योर्ध्वा व्यवस्थितः नीलतो यदमध्यस्था विद्युल्केवभास्वरा नीवारशोकवत्तन्वी पीता भास्यत्यणोपमा तस्या शिखाया मध्ये परमात्मा व्यवस्थिता स ब्रह्म स शिवः स हरिसेन्द्र सोऽक्षरः परमस्वराट् ॐ तद्ब्रह्मा ॐ तद्वायो ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरो नमः अन्तश्चरति भूतेषु गुहायां विश्वमूर्तिषु त्वं यज्ञस्त्वमिन्द्रस्त्वं ऋत्वं चन्द्रमस्त्वं प्रजापतिः त्वं तदाप आपो ज्योतिरसो अमृतं भूर्भुवः स्वरं ऋतगं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि
तन्नो विष्णु प्रचोदयात्। ॐ जातवेदसे सुनवामसो ममराति यतो निदहाति वेदः स नः पर्षतति दुर्गाणि विश्वानावसिन्धुन्दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्ति वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीगं शरणमा प्रपद्ये सुतरसि तरसे नमः। अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पोश्च प्रत्वे बहुला नवुर्वि पवातोकायतनया शय्योः विश्वानि न दुर्गा जातवेद सिन्धुन्नरावादुरिता पर्षे अग्ने अत्रिवन्मनसा गृणान् अस्माकं बाध्यविता तनूनां पृतनाजितगं धाम मुग्रमग्निगं हुवेम परमा सदस्तात् स नः पर्षतति दुर्गाणि विश्वाक्षाम् अतिदुरितात्यग्निः प्रत्नोषिकभिड्य अध्वरे सनाच्च होतानव्यशसत्सि स्वाञ्चाग्ने तनुवं प्रयस्वास्मभ्यञ्च सौभगमजस्व गोभिर्जुष्टमयि जोनिषिक्तं तवेन्द्रविष्णो तनुसञ्चरेम नाकस्य पृष्ठमभिसंवसानो वैष्णवीं लोकयमानयन्ताम् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात्। ॐ शान्ति शान्ति शान्ति। ॐ शन्नो मित्रस्य वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि तन्मं वदिष्यामि तन्मामवतो तद्वक्तारमवतो अवतु माम् अवतु वक्तारम्। ॐ शान्ति शान्ति शान्ति। ॐ शन्नो मित्रस्य वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिशं ऋतमवादिशं सत्यमवादिशं तन्मामावीत तद्वक्तारमावीत आविर्माम् आविर्वक्तारम्। ॐ शान्ति शान्ति शान्तिः।